अद्यस्य दिवसः यद्यपि रविवासरः विश्रामस्य दिवसः अस्ति, तर्हि अपि वयं सर्वे अत्र उत्सुकाः, संस्कृत पठनार्थम् उत्सुकाः। अतः भवन्तः सर्वेभ्यः अभिनन्दनानि। अस्तु, अग्रे गच्छामः। एतावत् प्रथमा विभक्ती कर्ता। म्यूट करा ज्यांच्या बॅकग्राऊंडला आवाज आहे। प्रथमा विभक्ती कर्ता, द्वितीया विभक्ती कर्म, तृतीया विभक्ती करण, चतुर्थी विभक्ती संप्रदान दानार्थे, पंचमी विभक्ती अपादान भिन्नीकरणं विलगीकरणं सेपरेशन फ्रॉम। एतावत् अस्माभिः दृष्टम्। अस्माभिः गीतद्वयं गीतं तेषु प्रथमः अस्ति सन्ततं पाहि मां संगीतश्यामले सर्वाधारे जननि रे सर्वाधारे जननी चिन्तितार्थप्रदे चिद्रूपिणी शिवे श्रीगुरुगुहसेविते शिवमोहाकारे सन्ततं पाहि मां संगीतश्यामळे सर्वाधारे जननि रे सर्वाधारे। प्रथमं गीतं, न तु प्रथमः, क्षम्यतां, प्रथमं गीतं। गीतं शब्दः नपुंसकलिङ्गम् अस्ति, अतः गीतं, गीतः न। द्वितीयं गीतम् आसीत् सामगानप्रिये कामकोटिनीलये शङ्करी सुन्दरी सारतर लहरी चण्डिके निर्मले कामिनी मोदिनी पाहि गुरुगुह जननी पाहि गुरुगुह जननी सामगान प्रिये कामकोटि निलये शंकरी सुंदरी सारतर लहरी। गीतद्वयं लघु लघु अस्ति, अतः आवर्तनं करोमि। शूरा वयम् इति गीतं किंचित बृहत् अस्ति, अतः आवर्तनं न करोमि। सरलं संस्कृत लघु गीतानाम् आवर्तनं करोमि, बृहत् गीतं तस्य आवर्तनं न करोमि। अस्तु, अद्य षष्ठी विभक्तिः, तां विभक्तिं द्रक्ष्यामः। षष्ठी विभक्ति कुत्र प्रयुज्यते, षष्ठी विभक्तेः कः अर्थः, एतत् सर्वं वयं पश्यामः। तत्पूर्वं सः एषः, सः बालकः एषः बालकः पुल्लिङ्ग, सः एषः, सा लता एषा लता, सा शाखा एषा शाखा, सः सा दूरम्, एषः एषा समीपम्। तथैव तत् एतत्, तत् एतत्, तत् दूरं नपुंसकलिङ्ग वस्तु व्यक्तिस्थानम्, एतत् समीपं वस्तु व्यक्तिस्थानम्। अस्तु, इदानीम् अग्रे गच्छामः।
ओ तत्पूर्वं किमपि दर्शयितुम् इच्छामि। लघुबालकानां दिनचर्या कथं भवेत् एकवारं शीघ्रं वदामि। एतत् पीडीएफ अहं प्रेषयिष्यामि अपि। उत्तमम् उत्तमम्। अहं प्रतिदिनं प्रातः 5 वादने उत्तिष्ठामि। 5 वादने लघुबालकाः, वृद्धाः, तरुणाः सर्वे उत्तिष्ठन्तु इति मम प्रार्थना। 5 वादने उत्तिष्ठामि। सा बालिका उत्थाय किं करोति? प्रथमं भूमेः वन्दनं करोमि, सरलं संस्कृत। माता पितरौ च नमामि, पठामि नमामि। ततः उष्णपानं करोमि, कवोष्णजलं पिबामि, उष्णजलं पिबामि। उषःपानं किमपि न खादित्वा जलं पिबामि। किमपि न खादित्वा किंचित उष्णं जलं, कोमट पाणी, मराठी मध्ये कवोष्ण जलं, कोमट पाणी। अहं सपाद 5 वादने शौचं करोमि, तदनन्तरं मुखप्रक्षालनं, दंतधावनं च करोमि। कसं केलं पाहिजे लहान मुलांनी किंवा आपण सुद्धा? अहं सपाद 5 वादने शौचं करोमि, तदनन्तरं मुखप्रक्षालनं करोमि, तदनन्तरं दन्तधावनं करोमि। अस्तु। सा अहं 5:30 सूर्यनमस्कारं योगासनं करोमि, योगासनं च करोमि। 5:30 सूर्यनमस्कारम् अनन्तरं योगासनं च करोमि। 6:00 स्वाध्यायं करोमि। अहं 6:00 स्वाध्यायं करोमि। अत्र दुर्दैवं किमस्ति? एषा दिनचर्या भारतस्य कोऽपि बालकः, कोऽपि इत्युक्ते कोऽपि इति न, किन्तु बहवः बालकाः एषा दिनचर्या न पालयन्ति। एतत् अस्माकं दुर्दैवम्। अतः बालकानां दर्जा, बालकानां श्रेणी उत्तमा नास्ति। सर्वथैव सर्वदा दूरवाणीं दूरभाषं पश्यति। अतः छात्राः अपि तादृशाः भवन्ति। यथा दूरवाणी तथा छात्राः। अस्तु, किन्तु एषा दिसते ना तुम्हाला? आम् आम्, द्रष्टुं शक्यते किल? एषा उत्तमा दिनचर्या। अहं 6:30 मम परिसरं स्वच्छं करोमि। देवा मम परिसरं स्वच्छं करोमि 6:30 उत्तमा दिनचर्या। ततः पादोन 7 एतत् अस्माभिः न दृष्टं। ह्यः पादोन न दृष्टम्, अतः इदानीं पश्यामः। ततः त्यानंतर पश्चात् पादोन 7 स्नानं करोमि। पादोन 7, 6:45, पादोन 7। अहं 7 प्रार्थनां करोमि, गीतापाठं च करोमि। 7 प्रार्थनां करोमि, गीतापाठं च करोमि। तदनन्तरं मातुः पितुः च चरणवन्दनं करोमि। अहं 6:30 प्रातराशं करोमि। प्रातराशं नाश्ता, अल्पाहारं नाश्ता, ब्रेकफास्ट। 7:30 तत्पश्चात् 8 विद्यालयं गच्छामि। उत्तमा दिनचर्या, आइडियल डेली रूटीन। अस्तु, इदानीं पश्यामः।
पश्यतु एकवारं पञ्चवादनं षड्वादनं सप्तवादनं अष्टवादनं सपाद पंचवादनं सपाद 15 पंचादश निमिषाः सपाद षड्वादनं सपाद सप्तवादनं सपाद अष्टवादनं पश्यतु पश्यन्तु सार्ध पंचवादनं सार्ध षड्वादनं सार्ध सप्तवादनं सार्ध अष्टवादनं पश्यन्तु सरलमेव अस्ति पादोन षड्वादनं पादोन सप्तवादनं पादोन अष्टवादनं पादोन नववादनं मराठी मध्ये यथा वदामः तथैव संस्कृत मध्ये पावणे 7 पादोन षड् पादोन सप्त पावणे 8 पादोन अष्ट एतदेव अद्य अस्माभिः न द्रष्टव्यः किन्तु तत्र उद्घाटितम् एव आसीत् अतः दर्शितवान् पश्यन्तु सर्वे इदानीं षष्ठीविभक्तेः अर्थाः षष्ठीविभक्तेः प्रयोगाः तान् सर्वान् प्रयोगान् पश्यामः कदा कदा अहमपि संस्कृतभाषणे त्रुटिं करोमि अस्तु अहं प्रतिदिनं न संस्कृतं वदामि इदानीं पाठयामि अतः संस्कृतं वदामि अस्तु एतत् न अभ्यासस्य विषयः पुल्लिंग सः इदानीं षष्ठी विभक्तिं पश्यामः षष्ठी विभक्ति 6th केस कः अर्थः कुत्र प्रयोगः करणीयः सर्वं सः हि तो तस्य सः तस्य एषः एतस्य सः तो तस्य त्याचा त्याची एषः हा एतस्य ह्याचा ह्याची ह्याचे सरलं वदामि सः बालकः तस्य बालकस्य पुत्रः तस्य बालकस्य मित्रम् ऐका थोडंसं जागृत राहा थोडा मोठा लेंदी विषय सः तो तस्य त्याचा षष्ठी विभक्तेः कः अर्थः संबंधः षष्ठी विभक्तेः अर्थः संबंधः जेव्हा मला संबंध सांगायचा आहे त्यावेळी षष्ठी विभक्ती वापरतो माझा फोन माझं पुस्तक माझं घर त्याचा मित्र त्याचे पैसे त्याचा शर्ट अत्र किं भवति संबंधः गंगेचं पाणी पंढरपूरचा विठ्ठल आळंदीचे ज्ञानोबाराय पैठणचे एकनाथ महाराज तेरचे गोरोबा काका अस्तु संबंध महाराष्ट्रस्य वसन्तः वसन्तस्य महाराष्ट्रः अस्तु सः तस्य एषः एतस्य अवगतवन्तः सः तस्य एषः एतस्य अग्रे पश्यन्तु सा ती तस्याः तिचा तिचे तिची ची ची सा तस्याः एषा एतस्याः किमपि न करोमि केवलम् एषः पूर्वं योजयामि सः एषः सा एषा तथैव तस्य एतस्य तस्याः एतस्याः यदि भवती भवतः भवान् किमपि न अवगच्छन्ति तर्हि मां विरमन्तु
विरमतु विरमतु महोदय, अहं किमपि न अवगच्छामि, पुनः एकवारं वदतु। अहं पुनः एकवारं न द्वित्रिवारं वदिष्यामि, चिन्ता नास्ति, किन्तु यत् पटे प्रचलन् अस्ति तत् मया मया अवगन्तव्यः, अवगच्छन्ति अवगन्तव्यः। अस्तु, सा तस्याः एषा एतस्याः, तत् तत् ते तस्य, एतत् एतस्य। यदि ध्यानेन पश्यन्ति तर्हि सः सः तस्य, तत् अपि तस्य। सरलमस्ति, अस्माभिः एतदेव स्मर्तव्यं। सा तस्याः, एषा एतस्याः, सः तस्यः, एषः एतस्यः। कः पुल्लिंग वदिष्यन्ति? नपुंसकलिंग समान अस्ति। पुल्लिंगं नपुंसकलिंगं समानमेव अस्ति। द्वितीया तृतीया विभक्तितः, कहते तः, तृतीया विभक्तितः पश्यन्तु, वनं वने वनानि प्रथमा, वनं वने वनानि द्वितीया, वनेन वनाभ्यां वनैः रामवत्। कळतंय का बघा? वनं वने वनानि प्रथमा, वनं वने वनानि द्वितीया, तृतीयातः सप्तमी पर्यन्तं रामवत्, पुल्लिंगवत्। अवगतं वा न? अवगतं, सम्यक् एव। सः राम अस्तु, इदानीं वाक्यानि रचयामः। आम् न? आम् आम्। एकवारं वदतु, सः तस्य, एषः एतस्य, सा तस्याः, एषा एतस्याः, तत् तस्य, एतत् एतस्य। बीना भगिनी वदतु एकवारं। सर पुल्लिंग स्त्रीलिंग सर्वं लिंगत्रयं वदन्तु। पुल्लिंग सः तस्य एतस्य एषः। स्त्रीलिंग कथं सः वदनीयं? शृणोतु शृणोतु, कथं वदनीयं? सः तस्य, एषः एतस्य। एतदेव। सः तस्य एषः एतस्य। स्त्रीलिंग आम्। सा तस्या एषा तस्याः एषा एतस्याः। नपुंसकलिंग नपुंसक नपुंसक नपुंसकलिंग तत् तस्य तत् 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 एतत् सॉरी तत् तस्य एतत् एतस्य। एतस्य। किरण भगिनी एकवारं वदतु। पुल्लिंग सः तस्य एषः एतस्य। स्त्रीलिंग स्त्रीलिंग सा कतिवारं वदामि? स्त्री स्त्री। स्त्री हा, सा तस्याः एषा एतस्याः। नपुंसकलिंग तत् तस्य एतत् एतस्य। एतस्य। हा, वदिष्यति अंजलि भगिनी। पुल्लिंगः सः तस्य एषः एतस्य। स्त्रीलिंगः सा तस्याः एषा एतस्याः। नपुंसकलिंगः नपुंसक नपुंसकलिंगः अनुस्वारः अस्ति। आम्। नपुंसकलिंगः तत् तस्य एतत् एतस्य।
उत्तमम्। अग्रे गच्छामः। इतोपि कः वक्तुमिच्छति, का वक्तुमिच्छति? वदन्तु। अत्र पुल्लिङ्गः इति न, पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गम्, अत्र दोषः अस्ति। अस्तु, पुल्लिङ्गः इति नपुंसकलिङ्गशब्दः। अस्तु, पुल्लिङ्गः पुल्लिङ्गशब्द नाहीये, तो नपुंसकलिङ्ग आहे। देवा देवा देवा, पुल्लिङ्गम् एतावत्, स्त्रीलिङ्गम् एतादृशं, नपुंसकलिङ्गम्। अस्तु, विसर्गः तत्र नास्ति, मया एतदेव वक्तव्यम्। विसर्गः तत्र नास्ति। पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग सर्वे नपुंसकलिङ्गानि सन्ति। अरे देवा, सगळे नपुंसकलिङ्ग शब्द आहेत, हा, विसर्ग नाही तिथे। अस्तु, कोपी कापी वक्तुमिच्छति? कोणाला बोलायचंय का? सह तस्य, एष एतस्य, एक कोणीतरी। अहं वदामि। वदतु। अहं वदामि। सॉरी, अहं वदामि। हम्म। पुल्लिङ्गः सः, पुल्लिङ्गं। सॉरी पुल्लिङ्गं सः तस्य, एषः एतस्य। स्त्रीलिङ्गं सा तस्याः, एषा एतस्याः। नपुंसकलिङ्गं तत् तस्य, एतत् एतस्य। उत्तमम् उत्तमम्। अत्र शोधनं करोमि, शोधनं दुरुस्त करायचं, शोधनं करोमि। अस्तु, अग्रे गच्छामः। किमर्थं समयं यापयामः? अस्तु, पश्यतु। सः वैद्यः, सः वैद्यः, सः कः? सः वैद्यः। वैद्यः। तस्य नाम, सः तो, तस्य नाम राजेशः। पत्र पश्यतु, पश्यन्तु। सः वैद्यः, तस्य नाम, तेषु तयोः मध्ये संबंधः अस्ति, त्याचं नाव। जिथे जिथे संबंध त्या त्या ठिकाणी कोणती विभक्ती? षष्ठी। सः वैद्यः, तस्य नाम राजेशः। कस्य नाम राजेशः? तस्य नाम राजेशः। तस्य नाम राजेशः। सः कः? सः वैद्यः। वैद्यः। सः कस्य नाम वैद्यः। राजेशः? तस्य नाम राजेशः। त्याचं नाव राजेश। कोणाचं नाव? कस्य। कोण? कः। हे पण लक्षात घ्या, सायमल्टेनियसली युगपद एतदेव एतत् अपि स्मरन्तु। सः कः, तस्य कस्य। तस्य नाम राजेशः। अस्तु, नारायणः। सः शिक्षकः, सः शिक्षकः, तस्य नाम नारायणः, तस्य नाम नारायणः। सः कः? सः शिक्षकः। तस्य, सर्वे वदन्तु, तस्य नाम किम्? तस्य नाम नारायणः। कस्य नाम नारायणः? तस्य नाम नारायणः। तस्य नाम नारायणः। सः छात्रः, सः छात्रः, तस्य नाम राहुलः, तस्य नाम राहुलः। इदानीं भवन्तः विठ्ठल महोदय, विठ्ठल महोदय प्रश्नं पृच्छतु। सः छात्रः कथं प्रश्नं प्रष्टव्यः? तस्य नाम राहुलः, अत्र कथं प्रश्नः प्रष्टव्यः? यदि बहु कोलाहलः, हाँ वदतु। छात्रः
नाम रघुः अस्ति। सः छात्रः नाम नाही नाही नाही, लक्ष द्या. म्यूट करो, लक्ष नसेल नाही. हा संतोष महोदय वदतु, प्रश्नान् पृच्छन्तु. संतोषः. सर इथे जरा माझ्या इथे गोंधळ आहे, मला बोलता नाही येणार. गोंधळ आहे, ठीक आहे. सह नेता, सह नेता, तस्य नाम नरेंद्रः. सह नेता, तस्य नाम नरेंद्रः. सह कः? सह सः नेता. नेता, तस्य नाम नरेंद्रः. कस्य नाम नरेंद्रः? तस्य नाम नरेंद्रः. तस्य नाम किम? तस्य नाम नरेंद्रः. नाव आणि नरेंद्र यांच्यामध्ये काहीतरी संबंध आहे. तो संबंध दाखवण्यासाठी कोणती विभक्ती? षष्ठी. षष्ठी. सह कः? सह सैनिकः. हा. तस्य नाम सुभाषः. तस्य नाम किम? तस्य नाम सैनिकस्य नाम सुभाषः. कस्य नाम सुभाषः? सैनिकस्य नाम हा, सैनिकस्य नाम, तस्य नाम सुभाषः. सुभाष चंद्र बोसः एव अस्माकं स्वातन्त्र्यं दत्तवान्. सर्वे स्मरन्तु, ये स्वातन्त्र्यं दत्तवन्तः ते प्राणान् त्यक्तवन्तः. ये जीविताः सन्ति ते कथम् अस्मभ्यं स्वातंत्र्यं दत्तवन्तः? न. ज्यांनी आपले प्राण दिले त्यांनी स्वातंत्र्य दिलेले. जे जिवंत आहेत त्यांनी कामं केलेली आहे, पण स्वातंत्र्य देण्यासाठी सुभाषचंद्र बोस. अतः बहवः पंडिताः जनाः वदन्ति सर्वत्र गांधी महोदयस्य स्थाने सुभाष महोदयस्य चित्रं भवेत्. पंडिताः जनाः. अन्यथा सर्वे वयं कांग्रेस युक्ताः बुद्ध्या कांग्रेस युक्ताः वयं सर्वे, अहमपि. किन्तु अहं किञ्चित् जागृतः अस्मि. अस्तु, सः सैनिकः, तस्य नाम सुभाषः. सः एव अस्माकं स्वातन्त्र्यं दत्तवान्. सः उक्तवान्, भवान् मह्यं रक्तं ददातु, अहं भवद्भ्यः स्वातन्त्र्यं यच्छामि. तुम मुझे खून दो, भवन्तः मह्यं रक्तं यच्छन्तु, अहं युष्मभ्यम् अहं भवद्भ्यः स्वातन्त्र्यं यच्छामि. अस्तु. सः एव अस्माकं नायकः, सः एव पूजनीयः. सः स्वस्य प्राणान् देशार्थं दत्तवान्, त्यक्तवान्, समर्पितवान्. अस्तु, कति वदामि तस्य विषये, सीमा नास्ति. सः आरक्षकः. सः आरक्षकः. सः कः? सः आरक्षकः. तस्य नाम किम्? तस्य नाम सिंगमः. तस्य नाम सिंगमः. तस्य नाम सिंगमः. आरक्षकस्य नाम सिंगमः. अस्तु. सः वैज्ञानिकः. तस्य नाम किम्? भास्करः. तस्य नाम भास्करः। अस्माकं भारते बहवः वैज्ञानिकाः आसन्, ये अन्वेषणं प्राचीन नहीं,
नूतनाः वैज्ञानिकाः कृतवन्तः तान् सर्वान् अन्वेषान् वयम् आविष्कारान् पूर्वमेव कृतवन्तः भवत्यः भवन्तः जानन्ति वा ये नूतनाः वैज्ञानिकाः सन्ति ते यान् आविष्कारान् इदानीं कृतवन्तः तान् सर्वान् आविष्कारान् अस्माकं वैज्ञानिकाः पूर्वमेव कृतवन्तः वयं we are different level people but our level has gone no level now म्हणजे कमी झाली वाढेल परत सह वैज्ञानिकः तस्य नाम भास्करः 38 बापरे सह कृषकः सह कः कृषिकः सह कः सः कृषिकः सह कृषिकः तस्य नाम बलिराजः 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 एतदपि भारतस्य दुर्दैवमस्ति यः सर्वेभ्यः अन्नं वस्त्रं यच्छति तस्य का अवस्था अस्ति अस्मिन् देशे अस्माकं देशे का अवस्था अस्ति यः सर्वेभ्यः वस्त्रं सर्वेभ्यः अन्नं यच्छति तस्य का अवस्था कथं भविष्यति भारतस्य न चिन्तयितुं शक्नोमि अस्तु तस्य नाम बलिराजः तस्य नाम किम् तस्य नाम बलिराजः बलिराजः सः कः सः कृषिकः कृषिकः कृषकः कृषिवलः बहवः नामानि एषः क्षत्रियः इदानीं सः तस्य अभवत् अधुना एषः एतस्य सर्वे सज्जाः सन्ति आम् वयं सज्जाः स्मः एषः क्षत्रियः एतस्य नाम रामः एतस्य नाम रामः एषः क्षत्रियः अस्तु इतः परं धनश्री भगिनी वदिष्यति पठतु एषः महाराजः एतस्य नाम प्रतापः प्रतापः बापरे 7 फुट एतस्य नाम प्रतापः किरण भगिनी एषः वीरः एतस्य नाम प्रताप भगत सिंह मंगल भगिनी बोला अस्ति वा नास्ति अस्तु वदति किल न कोऽपि कापि वदन्तु एषः वैज्ञानिकः एतस्य नाम भगतसिंहः अच्छा कलामः सॉरी एतस्य नाम कलामः अस्तु एषः विठ्ठल महोदय वदतु एषः नाम देवः एषः देवः एतस्य नाम कृष्णः अस्तु सम्यक् सः कः सः महादेवः तस्य नाम महादेवः तस्य नाम किम् तस्य नाम शिवाजी महाराज छत्रपति शिवाजी महाराज छत्रपति शिवराजः शेर शिवराज अस्तु एषः नेता एतस्य नाम किम् एतस्य नाम नरेंद्र मोदी
एषः स्वातन्त्र्यवीरः एतस्य नाम किम्? सावरकर. एतस्य नाम वी.दा. सावरकरः. विनायकः विनायक दामोदर सावरकर. तस्य नाम विनायकः. विनायकः. आपल्या भारताचे शब्दाः न सन्ति कोशे. हा, एषः सैनिकः एतस्य नाम किम्? एतस्य नाम सन्दीपः. हा, अत्र चित्रपटमपि अस्ति मेजर. अस्तु, पश्यन्तु, उत्तममस्ति. एषः गायकः एतस्य नाम किम्? SP सुब्रमण्यम. हा, एतस्य नाम सुब्रमण्यम. एषः कः? एतस्य नाम किम्? विश्वनाथन. एतस्य नाम विश्वनाथ. एतस्य नाम विश्वनाथः. विश्वनाथनः आनन्दः. अस्तु, एतस्य नाम विश्वनाथः अस्ति. एषः वेदः एतस्य नाम किम्? एतस्य नाम ऋग्वेदः। अस्तु, एतत् सर्वम् अवगतवन्तः? सम्यक् आम्. अवगतवन्तः. एषः सः तस्य एषः एतस्य. कथं प्रश्नः प्रष्टव्यः, कथम् उत्तरं दातव्यं, सर्वं स्पष्टं भवेत् इति मम आकाङ्क्षा. अस्तु, अग्रे गच्छामः. उत्तमः बालकः दण्डेन किमपि दर्शयति अस्मान्. सा वैद्या. सा वैद्या. तस्याः नाम रमा अस्ति. अवगतम्? अस्ति, सर्वत्र अस्ति. तस्याः नाम रमा. सा का? सा वैद्या. तस्याः नाम रमा. सा शिक्षिका. सा शिक्षिका. तस्याः नाम प्रभा. तस्याः नाम प्रभा. कः? धनश्री भगिनी वदतु. प्रश्नान् अपि पृच्छन्तु. सा का? हा, सा छात्रा. उत्तमम्. सा नाम किम्? सा नहीं, नाम किम्? कस्याः नाम किम्? तस्याः नाम प्रभा. उत्तमम्. कस्याः नाम प्रभा? तस्याः नाम प्रभा. कोणाचं नाव प्रभा? तिचं नाव प्रभा. किंवा छात्रायाः, पण ते राहू द्या आता. छात्रायाः नाम प्रभा. विद्यार्थिनीचं नाव प्रभा. कस्याः? तस्याः. का? सा. तस्याः नाम लता, न तु प्रभा. प्रभा तु शिक्षिकायाः नाम. अस्तु, अंजलि भगिनी. सा गायिका. सा का? सा गायिका. सा गायिका. कस्याः नाम लता. तस्याः नाम लता. लता. आधी प्रश्न, आधी उत्तर वाचायचं, मग प्रश्न, मग परत उत्तर. रिपिटेशन, आवर्तनानि. तस्याः नाम लता. कस्याः नाम लता. तस्याः नाम लता. म्हणजे असं बोलण्यातून काय होतं, शब्द जिभेवरती रुळतात. म्हणून आपण तेच परत बोलतोय. अस्तु, किरण भगिनी वदतु. एषाः सॉरी एषा लता. एषा गायिका. एषा गायिका. एतस्या नाम लता.
एतस्याः दोन टिंब विसरायचे नाहीत. एतस्याः नाम लता. एतस्याः नाम लता. अस्तु. अग्रे संतोष. आता काय म्हणायचंय सध्या मी सांगतो. थोडा गोंधळ आहे माझी इथे त्यामुळे. अस्तु अस्तु क्षम्यतां क्षम्यतां. हम्म. कः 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 का विठ्ठल महोदय. एषा तपस्विनी हम्म. का तपस्विनी एषा तपस्विनी एतस्या नाम शारदा. एतस्याः नाम शारदा. इदानीं छात्रत्रयमेव सन्ति. येषां पृष्ठतः कोऽपि कोलाहलं नास्ति. अस्तु सर्वे तूष्णीं भवन्तु, म्यूट् मध्ये भवन्तु. अस्तु अहं तानेव पृच्छामि. किरण भगिनी. वाह किरण. किरण भगिनी. एषा तपस्विनी न सॉरी तपस्विनी. एषा आरक्षकी एतस्याः नाम किरण बेदी. किरण बेदी अस्ति. एषा आरक्षकी. आरक्षकः पुल्लिङ्गः शब्दः. आरक्षकी स्त्रीलिंगम शब्दः. एतस्याः नाम किरण बेदी. अंजली भगिनी. अजून कोण आहे का ज्याच्या बॅकग्राऊंड मध्ये नॉइज नाही पण मी विसरतोय त्यांना विचारायला. प्लीज सांगा. एषा राष्ट्रदेवी. एतस्याः नाम भारतमाता. भारतमाता. भारतमाता बुध जनगीता. अस्तु. सा योद्धा. सा मनकर्णिका. सा मनकर्णिका. सा राणी. झाशीची राणी हा. मनकर्णिका नाव आहे त्यांचं. सा योद्धा. तस्याः नाम किम. तुम्हाला बनवायचे वाक्य. सा तस्याः. आता मगाशी आपण एषः एतस्य बघितलं. आता सा तस्याः बघूया. वदन्तु शीघ्रं शीघ्रं. सा सा योद्धा. तस्याः नाम लक्ष्मीबाई. लक्ष्मीबाई. अस्तु. धनश्री ताई. धनश्री भगिनी. सा गायिका. तस्याः नाम MS MS सुब्रमण्यम. शुभलक्ष्मी. सुब्बलक्ष्मी. क्षमस्व. तस्याः नाम MS सुब्बलक्ष्मी. सा अंतराळ. अंतरिक्ष. कल्पना चावला. का अस्ति सा. अंतराळाला काय म्हणतात. सा अंतराळवीरा. अंतराळवीरा. सध्या मला येत आठवते. सा अंतराळ. तस्याः नाम कल्पना. कल्पना चावला. कल्पना. सा का. सा सुषमा स्वराज. सा नेता. मुख्यमंत्री. सा नेत्री. सा नेत्री. नेत्री. सा नेत्री. तस्याः नाम सुषमा स्वराज. सुषमा तस्याः स्वराज. नाम सुषमा. अस्तु. सा अर्थमंत्री. I don't know. It's okay. सा अर्थमंत्री. तस्याः नाम
निर्मला. निर्मला सीतारामन फायनान्स मिनिस्टर, वित्तमंत्री. वित्तमंत्रिणी, मंत्री पुल्लिंग, मंत्रिणी स्त्रीलिंग. पुढचं तुम्हाला बनवायचंय. अग्रिमम चित्रम दृष्ट्वा षष्ठी विभक्ते वाक्यम वदन्तु. धाविका. एषा का एषा न, सा सा का सा धाविका. सा धाविका एतस्या तस्याः तस्या नाम तस्या धाविका तस्याः नाम तस्याः नाम दास. तस्याः नाम दास. दास. सा धाविका तस्याः नाम दास. दास हा. सा धाविका. आधी तुम्हाला इन जनरल सांगायचंय. सा योद्धा, सा गायिका, सा अंतराळवीरा, सा मुख्यमंत्रिणी, सा वित्तमंत्रिणी, असं पहिला नॉर्मल आणि नंतर त्याच्यात नाव. सा का गणितज्ञ सा का कोण आहेत मला नाही माहिती बरं का. शकुंतला देवी. हा, पण कोण होत्या त्या म्हणजे. त्यांची मेमरी खूप शार्प होती सर. ओके. आणि म्हणजे काय त्यांचे पटापट त्या गणित सोडवायच्या खूप. ह्युमन कॉम्प्युटर म्हणले बघा त्यांना. अस्तु. सा बुद्धिमती. सा बुद्धिमती. पुढे बोला. कसं बोलणार. तस्याः नाम शकुंतला देवी. तस्याः नाम शकुंतला. अस्तु. अयो. सा अभिनेत्री. सा अभिनेत्री. तस्याः नाम बोला. ऐश्वर्या बच्चन. ऐश्वर्या. तस्याः नाम ऐश्वर्या. अवगतं किल. सः तस्य, एषः एतस्य, सा तस्याः, एषा एतस्याः. अन्तिमः किमस्ति. अस्तु. एतत् अवगतं किल. अवगतम्. इदानीम् एकं गीतं न गातुं शक्नोति. ओके. हा. अस्तु. मम लेखनी. मम लेखनी. संबंध षष्ठी. अहम, मी, मम, माझ, माझी, माझा. मम दूरभाषः. मम दूरभाषः. मम संगणकः. मम संगणकः. मम गृहम्. मम गृहम्. मम कारयानम्. मम कारयानम्. चतुश्चक्रिका. चतुश्चक्रिकायानं कारयानं. मम विद्यालय. मम कंप्यूटर लॅब. मम कार्यालयम्. मम कार्यालयम्. मम क्षेत्रम्. मम ग्रामः. मम ग्रामः. मम देशः. मम देशः. पश्यतु. मम लेखनी. मम दूरवाणी. मम संगणकः. मम गृहम्. मम कारयानं. मम कार्यालयं. मम ग्रामः. मम देशः.
अस्तु इतोपि अस्ति ओके एकं गीतं न गीतम् अद्य न गीतम् अस्तु एतत् स्पष्टमस्ति किल अस्तु धनश्री भगिनी शीघ्रं गायामः श्वः श्वः षष्ठीविभक्ति अत्र पूर्णा न अभवत् षष्ठीविभक्तिः किञ्चित् बृहत् विषयः अस्ति अतः बहुकालपर्यन्तं चलिष्यति इदानीं गीताश्लोकं निमिषद्वयम् अस्ति तर्हि गीताश्लोकं पश्यामः उत्तमं गीताश्लोकं मया चित्तवान् ह्यः किन्तु समयाभावात् प्रस्तुतीकरणं कर्तुं न शक्नोमि अत्र अस्ति श्लोकः अंजलि भगिनी श्रीभगवानुवाच श्रीभगवानुवाच मय्यासक्तमनो ये माम् मय्यासक्तमनो ये माम् सॉरी मय्यासक्तमनाः पार्थ मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु यथा ज्ञास्यसि तच्छृणु मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। उत्तमं सप्तमे अध्याये प्रथमः श्लोकः एषः अस्ति एतस्मिन् श्लोके सर्वे तूष्णीं भवतु म्यूट् म्यूट् उत्तमः श्लोकः सर्वोत्तमः श्लोकः भगवान् एतस्मिन् श्लोके वदति अहं कदा ज्ञानं ददामि अहं कदा ज्ञानं ददामि एतस्मात् अपि उत्तमः अर्थः भविष्यति कदा ज्ञान प्राप्तुं समर्थः भविष्यसि भवान् कदा भवती कदा ज्ञान प्राप्तुं समर्थः भविष्यति इति अस्मिन् श्लोके उक्तवान् भगवान् उत्तमः श्लोकः भगवान् वदति अहं मया कथं विषयः ज्ञातव्यः किमपि विषय कोऽपि विषयः भवेत् किन्तु तस्य विषयस्य ज्ञानं कथं भवेत् इति भगवान् वदति सर्वे पश्यन्तु एतस्मिन् श्लोके भगवान् वदति अहं तुभ्यं ज्ञानं कदा ददामि कदा ददामि ज्ञानं कथं भवेत् ज्ञान कसं असं झालं पाहिजे आणि ज्ञान एखाद्या माणसाला कधी भेटतं दोन गोष्टी भगवान सांगतात ज्ञान कधी भेटतं आणि ज्ञान कसं जाणलं पाहिजे वाव ब्युटिफुल अत्युत्तमम अतिसुंदरम मयि आसक्तः
बघा आता भगवान या ठिकाणी स्वतःबद्दलचं ज्ञान देत आहेत भगवान. भगवान काय दोन शब्द वापरतात. शब्द द्वयम नियोजयती भगवान कृष्ण. आसक्त मना हा मद आश्रय. काय शब्द येते माहिती का? तुमचं मन कुठे गुंतलेलं आहे आणि तुम्हाला कोणामध्ये विश्वास आहे, या दोन गोष्टी जर तुमच्या एका ठिकाणी असतील तर तुम्हाला नक्कीच ती गोष्ट प्राप्त होईल, तुम्हाला ते ज्ञान होऊन जाईल. आय लव्ह दिस श्लोक. भगवान सांगतात मी तुला ज्ञान का सांगतोय? मयी आसक्त मनाहा, तुझं सगळं चित्त माझ्यात गुंतलेले एक, म्हणून तुला सांगतो. मद आश्रय, तुझ्यावरती कुठलं पण संकट आल्यानंतर तू माझा आश्रय करतोस म्हणून तुला सांगतो. भवतः मनः मयि आसक्तः भगवती आसक्तः ईश्वरे आसक्तः अस्ति अतः ज्ञानं ददामि. भवतः मनः मयि आश्रयं स्वीकरोति मयि विश्वसति अतः ज्ञानं ददामि. अर्जुना, तुझं मन माझ्या ठिकाणी गुंतलेलं रंगलेलं आहे आणि तुला माझ्याशिवाय दुसऱ्या कोणातही विश्वास नाही म्हणून तुला ज्ञान सांगतो. आता आपलंच आहे का? बघा, आपल्याला एखादी गोष्ट पाहिजे तर त्याच्यामध्ये मन आसक्त झालं पाहिजे. समजा मला घर घ्यायचंय, घर सोडून दुसरं डोक्यात काहीच नसलं पाहिजे. तुम्हाला गाडी घ्यायची, गाडी सोडून डोक्यात 24 तास दुसरं काहीच नसलं पाहिजे. एक आसक्त त्या ठिकाणी मन असेल, ती गोष्ट आपल्याला मिळतेच. आणि मद आश्रय, त्या गोष्टीमध्ये जर आपला आश्रय बुद्धी असेल की नाही, घर घेतलं म्हणजे सगळं झालं, मग तुम्ही घर घेणारच. तुमचं मन आसक्त पाहिजे आणि तुमचं त्या ठिकाणी आश्रय बुद्धी पाहिजे की हे घेतल्यानंतर माझं चांगलं होणार आहे, मगच ते होणार. पण या ठिकाणी भगवान सांगतात तुझं मन माझ्यात आहे पूर्ण आणि तू मला सोडून दुसऱ्या कोणालाच आश्रय मानत नाही म्हणून मी तुला ज्ञान सांगतो. एखादी गोष्ट कधी प्राप्त होते? जेव्हा मन त्याच्यामध्ये आसक्त असेल आणि मन त्याचा आश्रय घेत असेल. आश्रय आसक्त वेगळ्या गोष्टीत प्रवचन करायला म्हणजे विश्लेषण करायला वेळ नाही. एखादी गोष्ट कशी जाणायची? असंशयम, त्या गोष्टीमध्ये ते कसलाच संशय नाही राहायला पाहिजे. आणि समग्रम, ती गोष्ट पूर्ण जाणून घ्यायची. आपलं काय होतं, आपण पूर्ण जाणत नाही. पूर्ण जाणली ना एखादी गोष्ट की संशय राहतात. आणि संशय आणि असमग्रम ज्ञान असलं की त्याचा काहीच उपयोग होत नाही. म्हणून भगवान सांगतात ज्ञान कसं मिळवावं? असंशयम, संशयच नसावा त्याच्यामध्ये. समग्रम म्हणजे संपूर्ण ज्ञान असावं, अर्धवट नसावं, पूर्ण ज्ञान असावं. आणि ते मी तुला सांगतो अर्जुना, ऐक. ते 7व्या अध्यायामध्ये भगवंताने सांगितलेलं आहे. खूप छान श्लोक आहे ते. एखादी गोष्ट आपल्याला संशय रहित कळाली पाहिजे आणि पूर्ण कळाली पाहिजे. अर्धी कळाली, संशय राहतात, म्हणून संशयही नको आणि पूर्णही कळाले पाहिजे. आणि देवाचाच आश्रय घेतला पाहिजे, देवामध्येच मन आसक्त झालं पाहिजे, असा थोडक्यात अर्थ. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांती शांती शांती. धन्यवाद सर. शुभरात्री.